श्री गणेशाष्टकम्। सर्वे ऊचुः यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणाद प्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत्सर्वमेतत्तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसङ्घा मनुष्या सदा तं गणेशं नमामो भजामः। यतो वह्निभानुभवो भूर्जलञ्चं यतः सागरश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमा वृक्षसङ्गः सदा तं गणेशं नमामो भजामः। यतो दानवः किन्नरा यक्षसङ्गा यतश्चारणा वारणाश्वापदाश्च यतः पक्षिकीटा यतो विरुद्धश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषदास्यो यतो विघ्ननाशो यतः कार्यसिद्धि सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्तो यतो भक्तविज्ञास्तथानेकरूपा यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणे नेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहिना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकण्ठा मनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। श्री गणेश उवाच पुनरुचे गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्या सर्वकार्यं भविष्यति। ये जपे दष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यान्तु सोऽष्टसिद्धिरवाप्नुयात्। यः पठेन्मासमात्रन्तु दशवारं दिने दिने समोचयेद्बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेद्विद्यां पुत्रार्तिपुत्रमाप्नुयात् वाञ्छितां लभते सर्वानेकाविंशतिवारतः। ये जपेत् परया भक्त्या गजाननपरो नरः एवमुक्त्वा ततो देवाश्चान्तर्धानं गतः प्रभुः। इति श्री गणेशपुराणे उपासनाखण्डे श्री गणेशाष्टकम्।